त्रिनवत्यधिकम् 1800 वर्षं महायात्रयोर्वर्षम्। एका भारतवर्षात् पश्चिमदिशाम्, इतरा पश्चिमदिशाया भारतवर्षम्। स्वामी विवेकानन्दो भारतवर्षस्याध्यात्मसन्देशं श्रावयितुं प्रयाति स्म पाश्चात्यजगत्। श्री अरविन्दश्च आयाति स्म पाश्चात्यजगतः तन्द्राया जाड्याच्च भारतवर्षं प्रबोधयितुम्। आङ्ग्लदेशे 14 वर्षाणि उषितः श्री अरविन्दः 93 वर्षस्यारम्भे मुम्बापुर्याम् अपोलो बन्दरस्थाने भारतमात्रा प्रगाढशान्त्या लिङ्गितः। 5 वर्षीयः स दार्जिलिङ्गे आङ्ग्ल कान्वेण्ट् विद्यालये प्रवेशितः आसीत्। 7 वर्षीयः स आङ्ग्लदेशं नीतः। तस्य पितरौ डॉक्टर कृष्णधन घोष, श्रीमती स्वर्णलता देवी, शिशुः श्री अरविन्दः। शैशवे विदेशीय भूमौ प्रवासितः श्री अरविन्दः अधीतवान् मैनचेस्टर, लंडन, केम्ब्रिड्ज इत्यादि स्थलेषु। अदीप्यत च सर्वत्र तेजस्विशिष्यरूपेण। किन्तु यदा ICS परीक्षाया उत्तरणकालः उपस्थितस्तदा अश्वारोहणे स्वेच्छया अनुपस्थितः तत्र अमान्यताम् अलभत। अपरिहार्यमासीत् सुशोभनाया दिव्यायाश्च भारतमातुः समाह्वानम्। आङ्ग्लदेशात् प्रस्थानात् पूर्वदिने तरुणः श्री अरविन्दो लिखत्, सरस्वती सा कमलासना मां समाह्वयत् शाश्वत हैमदेशान्। गङ्गा द्रवेद् यत्र हि दक्षिणाब्धिं स्वर्गप्रसूनैः परिपूर्णकूला। भारतवर्षमागत्य श्री अरविन्दो वटोदरे गायकवाड महाराज सायाजीरावेण दत्तं कार्यं स्व्यकरोत्। प्रथमं स महाराजस्य सचिवरूपेण, परं महाराजविद्यालये आङ्ग्ल्याः फ्रान्स्याश्च प्राध्यापकरूपेण, तत्पश्चात् उपप्रधानाचार्यतया, अन्ते च कार्यकारी प्रधानाचार्यतया कार्यमकरोत्। तत्र 13 वर्षाणि गतानि। अत्रान्तरे एव तेन मृणालिनी देवी परिणीता। तदानीमपि श्री अरविन्दस्य प्रधानकर्माणि विरलतया बाह्यतो बोध्यानि आसन्। भारतमातुरन्तरात्मना सह, तस्या अद्भुत सांस्कृतिकपरम्परया सह तस्यान्तरसम्बन्धो वर्धते स्म। सोजानात् यत् सृष्टेर्मानवनियतेश्च परम रहस्यानि अत्र निगूढानि। श्री अरविन्दस्य भारतमाता नासीत् कश्चित् भूखण्डः, सा आसीत् कापि शक्तिः, देवशक्तिः। तदानीं तस्याः स्वतन्त्रतैव श्री अरविन्दस्य प्रथमध्येयम् अभूत्। श्री अरविन्दस्य निर्देशमनुसृत्य तस्य विश्वास्याः केचित् कर्मवीरा भारते केषुचित् स्थानेषु गुप्तदलानि समायोजयन्। एतेषां गुप्तदलानां वीरसदस्याः स्वतन्त्रतायाः कृते किमपि उत्स्रष्टुं सज्जा आसन्। तदा समस्तराष्ट्रस्य राजनैतिकोत्थानाय आधारनिर्माणमेव तस्य प्रधानमुद्देश्यं नासीत्। भगवता ऐक्यं लब्धुं कृतसङ्कल्प आसीत् असौ। एकदा अत्र काश्मीरेषु शङ्कराचार्यशिखरे तेन अनायासं लब्धः शून्यब्रह्मणोऽनुभवः। अनुभवात् परम् अनुभवः। किन्तु तदापि तस्य प्रथमं प्रधानं च ध्येयमासीत् भारतवर्षस्य जागरणं, स्वातन्त्र्यं च। तत्कालीनं शासनं भारतवर्षे, विशेषेण बङ्गप्रदेशे उद्भवन्तीं राष्ट्रियभावनां साङ्घातिकतया प्रहर्तुम् अवाञ्छत्। लॉर्ड कर्जन् बङ्गभङ्गस्य दुर्भावपूर्णां योजनां प्रास्तावयत्। तत्कालं जनैः प्रबलविरोधः कृतः। कस्मिन्नपि विशालजनसम्मर्दे राजा सुबोध मल्लिक नेतृत्वे सर्वे देशप्रेमिणः, शिक्षाविदश्च राष्ट्रियमहाविद्यालयस्य स्थापनाया निश्चयं कृत्वा तं न्यमन्त्रयन् तस्य भारग्रहणाय।
वटोदरे प्रचुरधनप्रदं भव्यसेवाकार्यं विहाय अत्यल्पवेतनं स्वीकृत्य श्री अरविन्दः कलिकातामागतः। अचिरमेव तदल्पवेतनमपि क्रमशः शून्यमभवत्। विख्यातः स्वदेशप्रेमी विपिनचन्द्रपाल वन्दे मातरमिति पत्रस्य समारम्भे साहाय्यार्थं तं न्यमन्त्रयत्। श्री अरविन्देन निमन्त्रणं स्वीकृतं। तस्य निर्देशने इदं पत्रम् अचिरमेव क्रान्त्या अग्रदूतोऽभवत्। श्री अरविन्दः सुदूरं द्रष्टुमशक्नोत् यद्वर्धमान असहयोगेन निष्क्रियप्रतिरोधेन च अस्मिन् देशे विदेशीशासकानां प्रशासनम् असम्भवं कर्तुं शक्यते। तस्मिन् आङ्ग्लवाणिज्यस्य बहिष्कारः, राजकीयसंस्थानां स्थाने राष्ट्रियविद्यालयानां स्थापना, मध्यस्थन्यायालयानां संयोजना, स्वयंसेवकदलरचना इति सर्वस्य समावेशः आसीत्। एतासु कापि योजना न निष्फला। अन्तिमजयः एतैरेव साधनैः प्राप्तः। राष्ट्रप्रेमप्रदर्शनकारिणां विरोधे रक्षिकैर्निर्दय हिंसा आरब्धा। वन्दे मातरं पत्रद्वारा राजद्रोहोपदेशाय श्री अरविन्दोऽभियुक्तः। प्रशासकानाम् एतादृक्दर्पपूर्णचेष्टाभिर्जनमानसे क्रोधः उद्दीपितः। वन्दे मातरम् अधिकतरं लोकप्रियमभवत्। श्री अरविन्दे राजद्रोहदोषारोपणस्य अस्मिन्नेव काले टैगोर महाकविना लिखिता सुविख्यात कविता प्रभोरविन्द प्रतिगृह्यतां मे रवीन्द्रनाथस्य कवेः प्रणामः। हे देशबन्धो मम बन्धुवर्य देशात्मनस्त्वं खलु मूर्तवाणी। प्रशासकानां प्रचेष्टा विफलाभूत्। श्री अरविन्देन अधुना स्वाधिकारः प्रतिपादितः। भारतवर्षस्य पूर्णस्वातन्त्र्ये पूर्णस्वराज्ये प्रथमोऽयं भारतमातुः पुत्रो य एवमाचरितवान्। अस्मिन् कर्मणि तस्य परमसहयोगी अभूत् राजनयज्ञः लोकमान्यतिलकः। 1750-तमवर्षे सूरताधिवेशने तत्कालीनाः सकलाः श्रेष्ठनेतारः उपस्थिताः आसन्। तत्र श्री अरविन्दस्य तिलकस्य च नेतृत्वे उग्रराष्ट्रियतावादिनां नम्रतावादिनां च परस्परं तीव्रमतविरोधो जातः। उग्रराष्ट्रियतावादिभिः पृथग् अधिवेशनं कृतं। श्री अरविन्दो लोकमान्यतिलकश्च लोके महागौरवं प्राप्नुताम्। सम्पूर्णभारतवर्षेण तयोर्लक्ष्यस्य सत्यता अवबुद्धा। भारतवर्षस्य युवकाः श्री अरविन्देन विमुग्धाः। यत्रापि स गतः तत्र सोऽभूतपूर्वं सम्मानं प्राप्नोत्। श्री अरविन्दो धूमकेतुवत् प्राकाशत्। कलिकातायां मुरारिपुकुर गार्डन्स् नामके श्री अरविन्दस्य पैतृकभूखण्डे क्रान्तिकारियुवकानां सर्वमुख्यकेन्द्राणि विदेशीशासकैः सहसाक्रान्तानि। समकालं च श्री अरविन्दो बन्दीकृतः। केम्ब्रिड्ज् विद्यालये श्री अरविन्दस्य प्राक्तनसहपाठी बीच्क्राफ्ट् महोदयस्य अध्यक्षतायाम् अयमभियोगः अलिपुरन्यायालये वर्षमेकं विचाराधीनः आसीत्। दैनन्दिनवृत्तान्तानां विवरणैर्मुख्यपत्राणि पूर्णानि आसन्। किन्तु यदा बाह्यं जगत् उत्तेजनापूर्णमासीत् तदा श्री अरविन्दः सुदूरस्थं नक्षत्रमिव अनासक्त आस्तत्। तदानीं तस्य सर्वभूतेषु प्रतिवस्तु प्रतिजनं वासुदेवदर्शनस्य परमाध्यात्मिकसिद्धिलाभो भवति स्म। तत्कालीनो विधिवक्ता श्री CR दास श्री अरविन्दस्य प्रतिरक्षार्थं स्वयं प्रतिवादी अभवत्। स एव पश्चात् देशबन्धुः चित्तरञ्जनः इति ख्यातिं लब्धवान्। सुविदिताः खलु ते शब्दाः यैः चित्तरञ्जनस्य वक्तव्यं निष्पन्नम्। अस्य विवादस्य शमनात् परं सुदीर्घकाले व्यतीते
धरां त्यक्त्वा तस्य दिवङ्गमनात् परं सुदीर्घकाले व्यतीते सः देशप्रेम्णः कविरिति राष्ट्रीयतायाः भविष्यवक्तेति मानवतायाः प्रेमीति गणयिष्यते। धरां त्यक्त्वा दिवङ्गतस्य तस्य सुदीर्घकाले व्यतीते न केवलं भारतवर्षे किन्तु सुविशालानां सागराणां भूखण्डानां च पारे तस्य शब्दाः भूयो भूयः प्रतिध्वनिताः भविष्यन्ति। तस्मात् वदाम्यहं यत् न स तिष्ठति केवलम् अस्य न्यायालयस्य सम्मुखे अपि तु इतिहासस्य उच्चन्यायालयस्य सम्मुखे। विमोचितः श्री अरविन्दः पत्रपत्रिकाभिर्देशवासिभिश्च ससोत्साहम् अभिनन्दितः महायोगी भारतवर्षस्य परमनेता इति रूपेण अभ्युद्गतश्च। वन्दे मातरं पत्रं निरुद्धम् श्री अरविन्देन अधुना आङ्ग्ल्यां कर्मयोगी बङ्गभाषायां च धर्म इति साप्ताहिकपत्रयोः सम्पादनम् आरब्धम्। श्री अरविन्दस्य लोकप्रियता अधुनापि विदेशी शासकानाम् असह्या आसीत्। तदा भगिनी निवेदिता श्री अरविन्दं प्रार्थयत् भारतदेशस्य त्यागाय, किन्तु स न स्वीकृतवान्। अथैकदा अकस्मात् श्री अरविन्देन चन्दननगरं याहि इत्यन्तरादेशो लब्धः। तस्यान्तरवाणी तमाश्वासयत् यत् भारतवर्षस्य स्वतन्त्रता ध्रुवा इति। तेन इदानीं नूतनक्षेत्रेषु नेतृत्वं स्वीकार्यम्। तस्यैव जन्मदिने ऑगस्ट मासे 15 तिथौ 47+1920 भारतं स्वतन्त्रम् अभूत्। चन्दननगरे श्री अरविन्देनादेशः प्राप्तः पुदुच्चेरीं गमनाय। मानवनियतेर् अदृष्टक्षितिजानि तेन मार्गणीयानि आसन्। चिज्जगति एतन्महाभियानार्थं विधात्रा पुदुच्चेरीति स्थानं निर्दिष्टम्। तत्र 10+1920 एप्रिल मासस्य 4 दिने श्री अरविन्दो निज प्रशंसकैरभ्युद्गतो नीतश्च श्री शङ्करचेट्टिगृहम्। कलिकातां त्यक्त्वा गतस्य तस्य विरोधे राजद्रोहात्मकलेखाय शासनेन आसेधादेशः प्रवर्तितः। परवर्ती आङ्ग्लप्रधानमन्त्री श्री रैम्से मैक्डोनल्ड् पुरा कलिकातायां श्री अरविन्दं मिलितवान्। तेनोक्तं यत् श्री अरविन्देन ब्राह्मी शान्तिरुपलब्धा। श्रमिकदलसंस्थापकः श्री कीर् हार्डी श्री मैक्डोनल्ड् महोदयं समर्थितवान्। श्री अरविन्द विरुद्धम् आसेधस्य आदेशप्रवर्तने च शासनस्य कुबुद्धिं गर्हितवान्। रोमारोला महोदयस्य मतेन श्री अरविन्दः अन्तिमो महर्षिः। अथ जम्बूद्वीपस्य यूरोपस्य च प्रतिभयोर् अद्य यावत् संसिद्धः पूर्णतमसमन्वयः। सोऽधुना योगनिरतः आसीत्। 14+1920 श्रीमाता फ्रान्सदेशादागता प्रथमवारं च श्री अरविन्दम् अमिलत्। फ्रान्सदेशे लब्धजन्मा श्रीमाता भुवि निज दिव्यलक्ष्यं प्रति सर्वदा सचेतना आसीत्। 14+1920 मार्च मासे 29 दिनाङ्के श्री अरविन्दं दृष्ट्वैव साभ्यजानात् यत् एषैव सा महाविभूतिर्याध्यात्मपथे मां निर्दिशति स्म। श्री अरविन्दं सम्प्रेक्ष्य श्रीमाता समलिखत्, ह्योऽस्माभिर्यस्य दर्शनं लब्धं जगति तस्योपस्थितिरेव प्रमाणं यदेकस्मिन् दिने समस्तान्धकारस्य रूपान्तरणं प्रकाशे भवितेति ध्रुवम्। 14+1920 श्री अरविन्देन आर्यनामकम् आङ्ग्लपत्रमारब्धम्। तस्यानेकप्रधानग्रन्थाः पूर्वमस्मिन्नेव धारावाहितया प्रकाशिताः। आङ्ग्ल्यां रचिते सावित्री नामक दीर्घतममहाकाव्ये साङ्गोपाङ्गवैश्वकाव्ये श्री अरविन्दो मानवस्य विकसन्तीं नियतिमुद्घाटयति। कस्यापि आङ्ग्लालोचकस्य मतेन सम्भवत इदं सर्वश्रेष्ठम् आङ्ग्लमहाकाव्यम्। महाभारतस्य कथानुसारेण सावित्र्याः सुगभीरपवित्रप्रेम्णा सत्यवतो मृत्युः पराजितः।
तथैव मानवजीवने मृत्युरूपेण प्रतिमूर्तेषु निखिलदुःखकष्टेषु एकस्मिन् दिने भगवतः परमप्रेम विजयी भविष्यति। 20+19-शततमवर्षे श्रीमाता स्थायीवासाय पुदुच्चेरीमागता। तामनु समवेतास्तस्याः शिशवो विश्वस्य सर्वदिग्भ्यः न ते संसारत्यागी सन्न्यासिनः, ते तु आध्यात्मिकसिद्धिमाश्रितस्य तस्य जीवनस्य साधका, यस्यादर्शः खलु इहैव अस्यां पृथिव्यां पार्थिवजीवने दिव्यजीवनस्य प्राप्तिः। एवं गच्छता कालेन श्री अरविन्दं मातरं च केन्द्रीकृत्य समवर्धत अयमाश्रमः। शाश्वती संपूर्णता प्रकल्पयति अस्मान् निज परिपूर्णतायाः प्रतिमूर्तौ। श्रीमाता श्री अरविन्दश्च मनुष्यं विकसन्तीं सत्तां मन्येते, यस्या ध्रुवा नियतिर्ननु उदात्तसत्तायां परिणतिः। वस्तुतः इदानीं जीवनस्य सर्वक्षेत्रेषु मनुष्यो यत् सङ्कटमनुभवति तत् सृष्टिविकासगतं सङ्कटं। सचेतनाभीप्सया मनुष्यो वर्तमानपरिस्थितिरतिक्रमितुं शक्नोति। भौतिकस्तरे निजकार्यं श्रीमात्रे प्रदाय श्री अरविन्दः 50+19-शततमवर्षे डिसेम्बर् मासे 5 दिनाङ्के पार्थिवदेहं त्यक्तवान्। चतुर्दिनानि सदेहस्तेन ज्योतिषा विभासिता आसीत् यत् श्री अरविन्दो अवातारयत्। पर्वतस्य उत्तुङ्गशिखरात् सवेगं प्रवहन्ती नदी पृथिव्यै अत्युग्रा भवेत्, परन्तु तदनु सैव नदी क्रोशानुक्रोशं पृथिवीं समृद्धयति। सम्भवतो देहत्यागरूपेण वीरोचितमहाबलिदानेन श्री अरविन्दोति मानसज्योतिषः महाप्रवाहं पृथिव्यै सुधरं व्यदधात्। तज्ज्योतिश्च प्रादुर्भविष्यति मानवस्य नूतननियतेरुषः काले। ज्योतिर्मयः स देहः समाधिस्थः कृतः डिसेम्बर् मासस्य 9 दिनाङ्के। श्रीमातुः शिलालेखोऽयं महाप्रभोर्देहस्य महत्तां प्रतिपादयति। सन्नुमस्त्वां नितमां कृतज्ञा य आसीदस्मद्विभोर्भौतिकविग्रहः, पुरस्ताद् नमामस्त्वां येन अस्मदर्थे तावत् कर्म कृतं, संघर्षः कृतः कृच्छ्राणि सोढानि आशंसितं तितिक्षितं। नमामस्त्वां येन प्रेप्सितं प्रयस्तं च सर्वं संकल्पितं साधितं च अस्मभ्यं। त्वां प्रणमामो वयं प्रार्थयामहे च, न विस्मरेम क्षणमप्येकं तत्सर्वं ऋणं यद्धारयामस्तुभ्यम्। अन्तरात्मना जडतत्त्वस्य जयेनैव राजिष्यतेऽत्र स्वर्गीयं सौन्दर्यं, न तु तस्य त्यागेन इति श्री अरविन्दस्य भाविदर्शनम्। अद्य यावदनाविष्कृताः सत्यस्य भास आविष्करोति सः श्रीमातुः शब्दैः। विश्वस्येतिहासे श्री अरविन्दो यस्य प्रतिनिधिः, न सा कापि शिक्षा न वा रहस्योन्मीलनमपि, तत् खलु साक्षात् परमेश्वरेण निर्दिष्टं ध्रुवं विधानम्।